इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। प्रधानमन्त्री नरेन्द्र मोदी अद्य आन्ध्रप्रदेशस्य पलनाडुमण्डलस्य चिलाकलूरिपेटानगरे सभायां भागग्रहणं करिष्यति। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशङ्करः उक्तवान् यत् भारतं स्वनिर्माणक्षेत्रे अधिकं ध्यानं दद्यात् चीनदेशापेक्षया सह स्पर्धां कर्तुम्। दिल्ली जलबोर्ड प्रकरणे दिल्ल्याः मुख्यमन्त्रिणम् अरविन्द केजरीवालं शमनम् इति प्रसार्य श्वः परिपृच्छायै आहूतवान्। भारतीयक्रीडकः गुलवीर सिंहः कैलिफोर्निया इत्यत्र 10,000 मीटर धावनस्पर्धायां द्वितीयं स्थानं प्राप्तवान्। अपि च महिला प्रीमियर लीग क्रिकेट क्रीडायाः अन्तिमं क्रीडा स्पर्धा अद्य रॉयल चैलेंजर्स बेंगलोर दलस्य दिल्ली कैपिटल्स दलं च मध्ये। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य आन्ध्रप्रदेशस्य पलनाडुमण्डलस्य चिलाकलूरिपेटानगरे सभायां भागग्रहणं करिष्यति। सः अद्य राष्ट्रियलोकतान्त्रिकगठबन्धनस्य एनडीए भारतीय जनता पक्षस्य तेलुगुदेशमपक्षस्य जनसेनापक्षस्य च घटकदलानां प्रतिनिधीनां सभायाम् अपि च सम्मिलितः भविष्यति। लोकसभानिर्वाचनमतिरिच्य आन्ध्रप्रदेशे अपि राज्यविधानसभानिर्वाचनं भविष्यति। तेलुगुदेशदलं 5 वर्षानन्तरम् अद्यावधौ पुनः एनडीए पक्षे सम्मिलितं जातम्। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशङ्करः उक्तवान् यत् भारतेन चीनदेशेन सह स्पर्धां कर्तुं स्वनिर्माणक्षेत्रे अधिकं ध्यानं दातव्यम्। एकस्य वार्ताहरसमूहस्य सम्मेलने सः अवदत् यत् चीनदेशेन सह न केवलं सीमविषयाः सन्ति अपितु बहवः आर्थिकविषयाः अपि सन्ति। डॉक्टर जयशङ्करः अवदत् यत् चीनस्य प्रतीकारः केवलं सशक्त अर्थव्यवस्थायाः कृते एव कर्तुं शक्यते। सः अवदत् यत् भारतेन केवलं गतदशके एव स्वस्य निर्माणक्षेत्रे ध्यानं प्रदत्तमस्ति। प्रवर्तननिदेशालयः दिल्ली जलबोर्ड इत्यत्र अनियमितता सम्बद्धे धनप्रवञ्चनाप्रकरणे दिल्ल्याः मुख्यमन्त्रिणम् अरविन्द केजरीवालं समनम् इति प्रसार्य श्वः परिपृच्छायै आहूतवान्। श्री केजरीवालं धनशोधननिवारण अधिनियमस्य अन्तर्गतं वक्तव्यं पञ्जीकर्तुम् उक्तवान्। इदं द्वितीयं प्रकरणम् अस्ति यदा केजरीवालं धनशोधनप्रकरणे समनम् इति प्रसारितम्। निदेशालयेन 8 वारम् आबकारी नीतिसम्बद्धप्रकरणे परिपृच्छायै समन् इति प्रसारितम्। 9 वारं प्रसार्य मार्चमासस्य 21तमे दिनाङ्के प्रस्तोतुम् उक्तम्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममे अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतीयसेनायाः एकं दलं सैन्याभ्यासार्थं सेशेल्स नगरं प्रति प्रस्थितः अस्ति। अयम् अभ्यासः मार्च मासस्य 18 दिनाङ्कात् मार्च मासस्य 27 दिनाङ्कपर्यन्तं प्रचलिष्यति। 2021 आरभ्य प्रतिद्वितीयवर्षे द्वयोः देशयोः मध्ये संयुक्तसैन्याभ्यासस्य आयोजनं भवति। अस्मिन् वर्षे भारतपक्षतः गोरखा राइफल्स इति सैन्यसमूहात् 45 सैनिकाः भागं गृह्णन्ति। रक्षामन्त्रालयानुसारम् अस्य अभ्यासस्य उद्देश्यं शान्तिरक्षण अभियानाय समन्वयेन सह कार्यं कुर्वन्तः कर्मकर्तारः च कौशलेषु निपुणतां प्राप्नुयुः। एतदतिरिच्य अयम् अभ्यासः द्वयोः देशयोः सैन्यसम्बन्धान् अपि सुदृढं करिष्यति। सममेव उभयोः देशयोः सेनाः परस्परम् उत्तमकार्यशैल्याः अनुभवं प्राप्तुं समर्थाः भविष्यन्ति। अभ्यासे परिनगरीयवातावरणे दुष्करघटनानां निवारणार्थं कौशलस्य विषये विशेषम् अवधानं भविष्यति। 4 राज्येषु लोकसभानिर्वाचनस्य विधानसभानिर्वाचनस्य च घोषणायाः अनन्तरं निर्वाचनायोगेन आदर्श आचारसंहितायाः प्रावधानानां प्रभावीरूपेण कार्यान्वयनार्थं निर्देशाः प्रदत्ताः।
सर्वेषां राज्यानां मन्त्रिमण्डलसचिवं मुख्यसचिवानां मुख्यनिर्वाचनपदाधिकारिणां च कृते लिखितपत्रे आयोगेन उक्तं यत् कोषस्य व्ययेन सर्वकारस्य उपलब्धीनां प्रकाशनम् इलेक्ट्रानिक् मुद्रितमाध्यमेषु कोऽपि विज्ञप्तिं न प्रख्यापयिष्यति। तत्र उक्तं यत् निर्वाचनघोषणायां तत्क्षणमेव सर्वकारस्य उपलब्धीनां प्रदर्शनं यत्किमपि विज्ञापनम् आहर्तुं वा स्थगनं कर्तुं मुख्यनिर्वाचनपदाधिकारिणः जिलानिर्वाचनपदाधिकारिणः च तात्कालिकं क्रियान्वयनं कर्तुं शक्नुवन्ति। सीईओ इत्यनेन राज्यविभागस्य अन्तर्जालीयपटलमाध्यमेन कस्यापि राजनैतिकपदाधिकारिणः छायाचित्रम् अपाकर्तुं वा गोपनार्थं तात्कालिकं क्रियान्वयनं कर्तुं शक्यते। आयोगेन उक्तं यत् निर्वाचनराज्यानाम् अन्तर्जालीयपटले आह्वानकेन्द्रे च परिवेदननिवारणतन्त्रम् अपि भविष्यति। कॉल सेंटर अर्थात् जनसूचनाकेन्द्रे जनेभ्यः सहायतार्थं निःशुल्कसङ्ख्या अस्ति 1950। पुनरेकवारं निःशुल्कसङ्ख्या अस्ति 1950। निर्वाचनायोगेन सर्वोच्चन्यायालयस्य वैधसङ्कल्पनायाः प्रपत्रेण प्राप्तम् अन्तर्जालीयसूचनाप्रपत्रम् अद्य निज अन्तर्जालीयतन्त्रांशे स्थापितमस्ति। एतत् सूचनात्मकं प्रपत्रं निर्वाचन आयोगस्य अन्तर्जालीयतन्त्रांशे www.eci.gov.in/candidate-political-party इति तन्त्रांशे द्रष्टुं शक्यन्ते। निर्वाचनायोगेन प्रोक्तं यत् सर्वोच्चन्यायालयस्य निर्देशानुसारं राजनैतिकदलानां निर्वाचनसम्बद्धसूचनाप्रपत्रं गुप्तमाध्यमेन प्रत्यावर्तितमस्ति। ऋतुविज्ञानविभागानुसारम् अद्य पश्चिमवङ्गस्य गङ्गाक्षेत्रेषु ओलावृष्टिः वज्रपातः च सम्भाव्यते। अस्मिन् क्षेत्रे आगामि 4 दिनानि यावत् वज्रविद्युत् प्रचण्डवायुना सह वर्षा सम्भवति। झारखण्ड, ओडिशा, विदर्भ, छत्तीसगढ़, पूर्वमध्यप्रदेशे इत्यादिषु क्षेत्रेषु च मार्च मासस्य 20 दिनाङ्कपर्यन्तं गर्जना, विद्युत् प्रचण्डवायुना च सह वृष्टिः भवितुं शक्नोति। आइस्लैण्ड् देशस्य रेजेन्स् प्रायद्वीपे ज्वालामुखी विस्फोटानन्तरं दक्षिणीय आइस्लैण्ड् इत्यत्र घोषणा कृता। गत दिसम्बर मासात् चतुर्थं वारं प्रायद्वीपे ज्वालामुखी विस्फोटो अभवत्। विस्फोटे अधिकमात्रायां धूमः, अग्निशेषाः वितरिताः। इमं पश्यन् अत्रत्येन लोकप्रियस्थलेन ब्लू लैगून् इत्यनेन सह निकटवर्तिनि क्षेत्राणि रिक्तानि कारितानि। भारतीयक्रीडकः गुलवीर सिंहः कैलिफोर्निया इत्यत्र सैन् जुआन् कैपिस्ट्रानो इत्यत्र पुरुषाणां 10,000 मीटर् धावनस्पर्धायां द्वितीयं स्थानं प्राप्तवान्। सः इमं धावनं 27 निमेषोत्तर 1:14.81 क्षणे पूर्णं कृतम्। महिला प्रीमियर लीग क्रिकेट क्रीडायाः अन्तिमं क्रीडास्पर्धा अद्य रॉयल चैलेंजर्स बेंगलौर दलस्य दिल्ली कैपिटल्स दलस्य च मध्ये क्रीडिष्यते। स्पर्धेषा सायं 7:30 नवदिल्ल्याः अरुण जेटली प्राङ्गणे भविष्यति। मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य आन्ध्रप्रदेशस्य पलनाडु मण्डलस्य चिलाकलूरिपेटा नगरे सभायां भागग्रहणं करिष्यति। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकर उक्तवान् यत् भारतं स्वनिर्माणक्षेत्रे अधिकं ध्यानं दद्यात् चीनदेशापेक्षया सह स्पर्धां कर्तुं। प्रवर्तननिदेशालयः दिल्ली जलबोर्ड प्रकरणे दिल्ल्याः मुख्यमन्त्रिणम् अरविन्द केजरीवालं समनम् इति प्रसारे श्वः परिपीक्षायै आहूतवान्। भारतीयक्रीडकः गुलवीर सिंहः कैलिफोर्निया इत्यत्र 10,000 मीटर् धावनस्पर्धां द्वितीयं स्थानं प्राप्तवान् इति वार्ताः।